त्रिषष्टितमः सर्गः सुग्रीव हर्षः ततो मूर्ध्ना निपतितम् वानरम् वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः उत्तिष्ठोत्तिष्ठ कस्मात् त्वम् पादयोः पतितो मम अभयम् ते भयम् वीर सर्वमेवाभिधीयताम् स तु विश्वासितस्तेन सुग्रीवेण महात्मना उत्थाय सुमहाप्राज्ञो वाक्यम् दधिमुखो ब्रवीत् नैव वृक्षरजसा राजन् न त्वया नापि वालिना वनम् निसृष्टपूर्वम् हि भक्षितम् तच्च वानरैः येभिः प्रदर्शिताश्चैव वानरा वनरक्षिभिः मधून्यचिन्तयित्वेमान् भक्षयन्ति पिबन्ति च शिष्टमत्रापविध्यन्ति भक्षयन्ति तथा परे निवार्यमाणास्ते सर्वे भ्रुकुटिम् दर्शयन्ति हि इमे हि संरब्धतराः तथा तैः सम्प्रदर्शिताः वारयन्तो वनात्तस्मात् क्रुद्धैर्वानरपुङ्गवैः ततस्तैर्बहुभिर्वीरैः वानरैर्वानरर्षभा संरक्तनयनैः क्रोधात् धरयः प्रविचालिताः पाणिभिर्निहताः केचिज्जानुभिराहताः प्रकृष्टाश्च यथा कामम् देवमार्गम् च दर्शिताः एवमेते हताः शूराः त्वयि तिष्ठति भर्तरि कृत्स्नम् मधुवनम् चैव प्रकामम् तैः प्रभक्ष्यते एवम् विज्ञाप्यमानम् तु सुग्रीवम् वानरर्षभम् अपृच्छत्तम् महाप्राज्ञो लक्ष्मणः परवीरः किमयम् वानरो राजन् वनपप्रत्युपस्थितः कम् चार्थमभिनिर्दिश्य दुःखितो वाक्यमब्रवीत् एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणम् प्रत्युवाचेदम् वाक्यम् वाक्यविशारदः आर्यलक्ष्मणसम्प्राह वीरो दधिमुखः कपिः अङ्गदप्रमुखैर्वीरैः भक्षितम् मधुवानरैः विचित्य दक्षिणामाशाम् आगतैर्हरिपुङ्गवैः नैषामकृतकृत्यानाम् ईदृशः स्यादुपक्रमः आगतैश्च प्रमथितम् यथा मधुवनम् हितैः धर्षितम् च वनम् कृत्स्नम् उपयुक्तम् च वानरैः वनम् यदभिपन्नम् तैः साधितम् कर्म वानरैः दृष्टा देवी न सन्देहो न चान्येन हनूमता न ह्यन्यः साधने हेतुः कर्मणोऽस्य हनूमतः कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायश्च वीर्यम् च श्रुतम् चापि प्रतिष्ठितम् जाम्बवान् यत्र नेता स्यात् अङ्गदश्च महाबलः हनूमांश्चाप्यधिष्ठाता न तस्य गतिरन्यता अङ्गदप्रमुखैर्वीरैः हतम् मधुवनम् किल वारयन्तश्च सहिताः तथा जानुभिराहताः एतदर्थमयम् प्राप्तो वक्तुम् मधुरवागिह नाम्ना दधिमुखो नाम हरिप्रख्यातविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः अभिगम्य तथा सर्वे पिबन्ति मधुवानराः न चाप्य दृष्ट्वा वैदेहीम् विश्रुता पुरुषर्षभा वनम् दत्तवरम् दिव्यम् दर्शयेयुर्वनौकसः ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुखाम् वाणीम् सुग्रीववदनाच्युताम् प्राहृष्यत भृशम् रामो लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदम् सुग्रीवस्तु प्रहृष्य च वनपालम् पुनर्वाक्यम् सुग्रीव प्रत्यभाषत प्रीतोऽस्मि सोऽहम् यद्भुक्तम्
वनं तैः कृतकर्मभिः मर्षितं मर्षणीयं च चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं हनुमत्प्रधानात् शाखा मृगांस्तान् मृगराजदर्पान् द्रष्टुं कृतार्थान् सह राघवाभ्याम् श्रोतुं च सीताधिगमे प्रयत्नम् प्रीतिस्फीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संहृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोतिमात्रं ननन्द। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायां संहितायां सुन्दरकाण्डे सुग्रीवहर्षो नाम 63तमः सर्गः।